काम्यार्थदानाय बद्धादराशेषलोकाय सेवानुसक्ताय भो। खद्योतसारेषु प्रत्यर्थिसार्थेषु मध्यन्नमार्ताण्डबिम्बा भवो। गर्विष्टगर्वाम्बुशोषार्यमात्युग्रनम्राम्बुदेर्यामिनीनाथ भो। घोरामयध्वान्तविध्वंसनोद्धाम देदीप्यमानार्कबिम्बा भवो।